प्रियव्रतस्य प्रियपुत्रभूतात् आग्नेद्रराजा दुतितो हि नाभिः त्वां दृष्टवानिष्टदमिष्टिमध्ये तवैव तुष्ट्यै कृतयज्ञकर्मा अभिष्टुतस्तत्र मुनीश्वरैस्त्वं राज्ञः स्वतुल्यं सुतमर्त्यमानः स्वयं जनिष्येह इति ब्रुवाणः तिरोददा बर्हिषि विश्वमूर्ते नाभिप्रियायाम् अथ मेरुदेव्यां त्वमंशतो भूः ऋषभाभिधानः अलोकसामान्य गुणप्रभावं प्रभाविताशेष जनप्रमोदः त्वयि त्रिलोकी भृतिराज्यभारं निधाय नाभिः सह मेरुदेव्या तपोवनं प्राप्य भवन्निषेवी गतः किलानन्दपदं पदं ते इन्द्रस्त्वदुत्कर्षकृतादमर्षात् ववर्षनास्मिन्न जनाभवर्षे यदा तदा त्वं निजयोगशक्त्या स्ववर्षमेन द्व्यदधासु वर्षम् जितेन्द्रदत्तां कमनीं जयन्तीम् अथोद्वहन्नात्मरताशयोऽपि अजिजनस्तत्र शतं तनूजान् येषां क्षितीशो भरतोग्रजन्मा नवाभवन् योगिवरा नवान्येत् अपालयन् भारतवर्षखण्डान् सैका त्वशीतिः तव शेषपुत्राः तपोबलात् भूसुरभूयमीयुः उक्त्वा सुतेभ्योऽथ मुनीन्द्रमध्ये विरक्तिभक्त्यन्वितमुक्तिमार्गम् स्वयं गतः पारमहंस्य वृत्तिम् अदा जडोत्मत्तपिशाचर्या परात्मभूतोऽपि परोपदेशं कुर्वन् भवान् सर्वनिरस्यमानः विकारहीनो विचचार कृत्स्नां महीम् अहीनात्मरसाभिलीनः शयुव्रतं गोमृगकाकचर्या चिरं चरन्नाप्य परं स्वरूपम् दवाकृताङ्गः कुटकाचले त्वं तापान् ममापाकुरु वातनाथ नारायण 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 नारायण